లక్ష్మీ నరసింహ స్తోత్రము. శ్రీమత్పయోనిధి నికేతన చక్రపాణే భోగీంద్ర భోగమనిరంజిత పుణ్యమూర్తే యోగీశ శాశ్వత శరణ్య భవాబ్ధిపోతా లక్ష్మీ నృసింహ మమ దేహి కరావలంబం ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटी सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्ता लक्ष्मीलसत्कुचसरोरुहराजहंसा लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रवरार्दितस्य आर्तस्य मच्चरनिधागनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारकूपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसागरविशालकरालकाला नक्रग्रहग्रसननिग्रहविग्रहस्य न्यग्रस्य रागरसनोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारवृक्षमघबीजमनन्तकर्मा शाखासतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितं पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारसर्पगणवक्त्रभयोग्रतीव्रा दंष्ट्राकरालविषदिग्धविनिष्टमूर्ते नागारिवाहनसुधाब्धिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारदावदहनातुरभीकरोरु ज्वालावलीभिरतिदग्धतनूरहर्षा त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारजालपतितस्य जगन्निवासा सर्वेन्द्रियार्थबडिशार्थ झषोपमस्य प्रोत्खण्डितप्रचुरताटकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् संसारभीकरकरीन्द्रकराभिघाता निष्पिष्टमर्मवपुषः सकलार्तिनाथा नाशा प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् आन्धस्य मे हृतविवेकमहाधनस्य चोरे प्रभो बलिभिरिन्द्रिय नादेयै मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मीपते कमलनाभसुरेश विष्णो वैकुण्ठकृष्णमधुसूदनपुष्कराक्षा ब्राह्मण्यकेशव जनार्दन वासुदेव देवेश देहि कृपणस्य करावलम्बम् यन्माययोजितवपुप्रचुरप्रवह मग्नार्थमत्र निवहोरुकरावलम्बम् लक्ष्मी नृसिंह चरणाब्जमधुव्रतेन
స్తోత్రం కృతం సుఖకరం భూమి భూవి శంకరేణ